सर्वे विद्यार्थिनां शुभ दीपावल्यां। भारते बहव उत्सवाः सन्ति, परन्तु भारतदेशे सर्वेषु उत्सवेषु दीपावली महान् उत्सवं वर्तते। यदा भगवान् श्रीराम माता सीताया सह लक्ष्मणेन सह अयोध्या प्रत्यागतवान् तदा सर्वे जनानां दीपावल्याम् उत्सवम् आरम्भवत। दीपानाम् आवली इति दीपावली। दीपे नगरं प्रकाशितं भवति। सर्वे जनानां नूतनानि वस्त्राणि क्रीणन्ति च परिधायन्ति। गृहे सर्वे मिलित्वा विविधान् पक्वानि रचयन्ति त्वं खादन्ति। बाला स्फोटकपदार्थानां स्फोटनं कुर्वन्ति। जना स्वमित्रान् परिजनान् सम्बन्धिजनानां सम्मिलितानाम् अभिवादयन्ति च। रात्रौ दीपकानां प्रज्वलन्ति। सर्वेषां मनानां मनोवादयन्ति हरन्ति। सर्वे जनां प्रसन्ना भवति। शुभ दीपावल्याम्।